नमो भगवते वासुदेवाय। श्रीभगवानुवाच कर्मणा दैवनेत्रेण जन्तुर्देहोपपत्तये स्त्रियाः प्रविष्ट उदरं पुंसोरेतः कणाश्रयः कललन्त्वेकरात्रेण पञ्चरात्रेण बुद्बुदम् दशाहेन तु कर्कन्धोः पेष्यण्डं वा ततः परम् मासेन तु शिरोद्वाभ्यां बाह्वङ्घ्र्याद्यङ्गविग्रहः नखलोमास्थिचर्माणि लिङ्गच्छिद्रोद्भवस्त्रिभिः चतुर्भिर्धातवः सप्त पञ्चभिः क्षुत्रडुद्भवः षड्भिर्जरायुणावीतः कुक्षौ भ्राम्यति दक्षिणे मातुर्जग्धान्नपानाद्दैरे दद्धातुरसम्मते शेते विण्मूत्रयोर्गर्ते स जन्तुर्जन्तुसम्भवे कृमिभिः क्षतसर्वाङ्गः सौकुमार्यात् प्रतिक्षणम् मूर्च्छामाप्नोत्युरुक्लेशस्तत्रत्यैः क्षुधितैर्मुहुः कटुतीक्ष्णोष्णलवणरूक्षाम्लादिभिरुल्बणैः मातृभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेदनः उल्बेन संवृतस्तस्मिन्नन्त्रैश्च बहिरावृतः आस्ते कृत्वा शिरः कुक्षौ भुग्नपृष्ठशिरोधरः अकल्पस्वाङ्गचेष्टायां शकुन्त इव पञ्जरे तत्र लब्धस्मृतिर्दैवात् कर्मजन्मशतोद्भवम् स्मरन् दीर्घमनुच्छ्वासं शर्म किन्नाम विन्दते आरभ्य सप्तमान्मासाल्लब्धबोधोऽपि वेपितः नैकत्रास्ते सूतिवातैर्विष्ठा भूरिव सोदरः नाथमानऋषिर्भीतः सप्तबद्धिः कृताञ्जलिः स्तुवीततं विक्लवया वाचा येनोदरेऽर्पितः। जन्तुरुवाच तस्योपसन्नमवितुं जगदिच्छयात्तनानातनोर्भुवि चलच्चरणारविन्दम् सोऽहं व्रजामि शरणं ह्यकुतो भयं मे येनेदृशी गतिरदर्श्यसतोऽनुरूपा यस्त्वत्र बद्ध इव कर्मभिरावृतात्मा भूतेन्द्रियाशयमयीमवलम्ब्य मायाम् आस्ते विशुद्धमविकारमखण्डबोधमातप्यमानहृदये वसितं नमामि यः पञ्चभूतरचिते रहितः शरीरे छन्दो यथेन्द्रियगुणार्थचिदात्मकोऽहम् तेना विकुण्ठमहिमानमृषिन्तमेनं वन्दे परं प्रकृतिपूरुषयोः पुमांसम् यन्माययोरुगुणकर्मनिबन्धनेऽस्मिन् सांसारिके पथि चरंस्तदभिश्रमेण नष्टस्मृतिः पुनरयं प्रवृणीतलोकं युक्त्या कया महदनुग्रहमन्तरेण ज्ञानं यदेतददधात् कतमः स देवस्त्रैकालिकं स्थिरचरेष्वनुवर्तितांशः तं जीवकर्मपदवीमनुवर्तमानास्तापत्रयोपशमनाय वयं भजेम देह्यन्यदेहविवरे जठराग्निना सृग्विण्मूत्रकूपपतितो भृशतप्तदेहः इच्छन्नितो विवसितुं गणयन् स्वमासान् निर्वास्यते कृपणधीर्भगवन् कदानु येनेदृशीं गतिमसौ दशमास्य ईश सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यतु कृतेन स दीननाथः को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात् पश्यत्यजं धिषणयाननु सप्तबद्धिः शारीरकेदमशरीर्यपरस्वदेहे यत्सृष्टया सन्तमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्यमिव प्रतीतम् सोऽहं वसन्नपि विभो बहुदुःखवासं गर्भान्न निर्जिगमिषे बहिरन्धकूपे यत्रोपयातमुपसर्पति देवमाया मिथ्यामतिर्यदनु संसृतिचक्रमेतत्
तस्मादहं विगतविक्लवमुद्धरिष्य आत्मानमाशु तमसः सुहृदात्मनैव भूयो यथा व्यसनमेतदनेकरन्ध्रं मामे भविष्यदुपसादितविष्णुपादः। कपिल उवाच एवं कृतमतिर्गर्भे दशमास्यस्तुवन् ऋषिः सद्यः क्षिपत्यवाचीनं प्रसूत्यै सूतिमारुतः तेनावसृष्टः सहसा कृत्वा वाक्षिर आतुरः विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो हतस्मृतिः पतितो भुव्यशृङ्गोत्रे विष्ठा भूरिव चेष्टते रोरोयति गते ज्ञाने विपरीताङ्गतिं गतः परच्छन्दन्न विदुषा पुष्यमाणो जनेन सह अनभिप्रेतमापन्नः प्रत्याख्यातुमनीश्वरः शायितो शुचिपर्यङ्के जन्तुस्वेदजदूषिते नेशः कण्डूजनेऽङ्गानामासनोत्थानचेष्टने तुदन्त्यामत्वचन्दं शामशकामत्कुणादयः रुदन्तं विगतज्ञानं कृमयः कृमिकं यथा इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धाभीप्सितो ज्ञानादिद्धमन्युश्चुचार्पितः सह देहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामिष्वन्ताय चात्मनः भूतैः पञ्चभिरारब्धे देहे देह्यबुधो सकृत् अहं ममेत्य सद्ग्राहः करोति कुमतिर्मतिम् तदर्थं कुरुते कर्म यद्बद्धो याति संसृतिम् यो नु याति ददत्क्लेशमविद्याकर्मबन्धनः यद्यसद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुस्तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धिश्रीर्ह्रीर्यशः क्षमा शमोदमो भगश्चेत् यत्सङ्गाद्याति संक्षयम् तेष्वशान्तेषु मूढेषु खण्डितात्मस्वसाधुषु सङ्गं न कुर्याच्छोच्येषु योषित्क्रीडामृगेषु च न तथास्य भवेन्मोहो बन्धश्चान्यप्रसङ्गतः योषित्सङ्गाद्यथा पुंसो यथा तत्सङ्गिसङ्गतः प्रजापतिः स्वान् दुहितरं दृष्ट्वा तद्रूपधर्षितः रोहिद्भूतां सोऽन्वधावदृक्षरूपीह तत्रपः तत्सृष्टसृष्टसृष्टेषु कोऽन्वखण्डितधीः पुमान् ऋषिन्नारायणमृते योषिन्मय्येह मायया बलं मे पश्य मायाया स्त्रीमय्या जयिनो दिशा या करोति पदाक्रान्तान् भ्रूविजृम्भेण केवलम् सङ्गं न कुर्यात् प्रमदासु जातु योगस्य पारं परमारुरुक्षुः मत्सेवया प्रतिलब्धात्मलाभो वदन्ति यानि रजद्वारमस्य योपयाति शनैर्माया योषिद्देव विनिर्मिता तामीक्षेतात्मनो मृत्युं तृणैः कूपमिवावृतम् यां मन्यते पतिं मोहान् मन्मायामृषभायति स्त्रीत्वं स्त्रीसङ्गतः प्राप्तो वित्तापत्यगृहप्रदम् तामात्मनो विजानीयात्पत्यपत्यगृहात्मकम् दैवोपसादितं मृत्युं मृगयोर्गायनं यथा देहेन जीवभूतेन लोकाल्लोकमनुव्रजन् भुञ्जान एव कर्माणि करोत्यविरतं पुमान् जीवो ह्यस्यानुगो देहो भूतेन्द्रियमनोमयः तन्निरोधोऽस्य मरणमाविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्येक्षायोग्यता यदा तत्पञ्चत्वमहं मानादुत्पत्तिर्द्रव्यदर्शनम् यथाक्ष्णोर्द्रव्यावयवदर्शनायोग्यता यदा
तदैव चक्षुषो द्रष्टुर्द्रष्टृत्वा योग्यतानयोः तस्मान्न कार्यः सन्त्रासो न कार्पण्यन्न सम्भ्रमः बुद्ध्वा जीवगतिम् धीरो मुक्तसङ्गश्चरेदिह सम्यग्दर्शनया बुद्ध्या योगवैराग्ययुक्तया मायाविरचिते लोके चरेन्यस्य कलेवरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने जीवगतिर्नामैकत्रिंशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनम्। गोविन्द गोविन्द।